रक्तांबरो रक्तवपुः किरीटे चतुर्मुखो मे गदो गदाधृक् धराश्रुतः शक्तिधरश्चशूले सदा मौष्यादवरदः प्रशान्तः धरणी गर्भसम्भूतं विद्युत्तेजसमप्रभं कुमारं शक्त्यस्तं च मङ्गलं प्रणमाम्यहम्। अढीणहर्ते नमस्तुभ्यं दुःखदारिद्र्यनाशिने नमामि द्योतमानाय सर्वकल्याणकारिणे देवदानवगन्धर्व यक्षराक्षसपन्नगाः सुखं यान्त्यतस्तस्मै नमो धरणिष्ठूनवे यो वक्रगतिमाप्नोति नृणां विघ्नं प्रेक्षते पूजितः सुखसौभाग्यं तस्मै क्षमासूनवे नमः। प्रसादं कुरु मे नाथ मङ्गलप्रदमङ्गलमेषवाहनदुरात्मन् पुत्रान् देहि धनं यशः धनं यशः। मंत्रमहाडवे मंगलस्तोत्रम् ओं तत्सत् ओम अनेन मंगलस्तोत्रपठनकृतेन मंगलदेवः प्रीयतान् नमः।